व्रज असृजतता सृष्टा इन्द्राग्ने अमागो हतागुं सोचायत् प्रजापतिरिन्द्राग्ने प्रजा अपाकुक्षतामिति सजेतमयेन्द्राग्नमेकादशकपालमवश्यत्तन्निलपत्तावस्मै प्रजाः प्रासाधयतामिन्द्राग्ने वाजेतस्य प्रजामपगोहतो जोलम् प्रजादेशम् प्रजान्न विन्दत ऐन्द्राग्नमेकादशकपालम् निर्वपेत् प्रजा कामयिन्द्राग्ने एवस्य न भागधे जैनोपधापतितावेवास्मै प्रजाम् प्रसाधयतो विन्दते प्रजामयेन्द्राग्नमेकादशकपालम् निर्वपेत् सर्धमानः क्षेत्रे वा सदा जयशुभेन्द्राग्ने एवस्येन भागधे जनोपधापतिताभ्यामेवेन्द्रियम् वेन्द्रियम् भ्रातृभुजस्य वृन्दे विपात्मना भ्रातृभुजेन जगत् भवादे तस्मादिन्द्रियम् वेर्यम् ग्रामदेयः सङ्ग्राममुपप्रजात्यैन्द्राग्नमेकादशकपालम् निर्वपेत् सङ्ग्राममुपप्रजास्यन्निन्द्राग्ने एव स्वेन आगत जनोपधापतितावेवास्मिन्निन्द्रियम् वेर्यम् धत्तः सहेन्द्रजेण वीर्येणोपप्रजा ध्वजयदितकम् सङ्ग्रामम् विवारेषगिन्द्रियेण वीर्येण ध्वजेयः सङ्ग्रामम् जयत्येन्द्राग्नमेकादशकपालम् निर्वपेत् सङ्ग्रामम् चित्रेन्द्राग्नि एव स्वेन भागते जेनोपधापतितावेवास्मिन्निन्द्रियम् वीर्यम् धत्तो नेन्द्रियेण वीर्येण ध्वजते पवारे तस्मादिन्द्रियम् वीर्यम् ग्रामधिगजयति जनतामेन्द्राग्नमेकादशकपालम् निर्वपे जनतामेष्यन्निन्द्राग्नि एव स्वेन भागते जैनोपधापतितावेवास्मिन्निन्द्रियम् वीर्यम् धत्तः सहेन्द्रियेण वीर्येण जनतामेति पौष्णम् चर्मण निर्वपेत् पोषापानिन्द्रियस्य वीर्यस्यानुपधानाभूषणमेव स्वेन भागथे जैनोपधापति स देवास्मानिन्द्रियम् वीर्यमनुप्रयच्छति क्षेत्रपत्यम् चरुम् निर्वपेत् जनतामागत्येयम् वै क्षेत्रस्य प्रतिरस्यामेव प्रतिष्ठत्यैन्द्राग्नमेकादशकपालमुपरिष्टान्निर्वपेदस्यामेव प्रतिष्ठायेन्द्रियम् वीर्यमुपरिष्टादात्मम् धत्ते अग्नदेव सिगृदे पुरोडाशमष्टाकपालम् निर्वपेद्योदशपौर्णमासजाजी सन्नमाभास्याम् वा पौर्णमासीम् वादिपादयेत्पथो वादेशोऽध्यपथे नयति योदशपौर्णमासजाजी सन्नमाभास्याम् वा पौर्णमासीम् वादिपादयत्यग्निमेव सिगृदग्निश्चेन भागथे जैनोपधापदश देवैनमपथात्मन्थामपि नयत्यनड्वा दक्षिणावहेह्येण समृद्ध्या अग्ने प्रतपदले पुरोडाशमष्टाकपालम् निर्वपेद्याहिताग्न्यः सन्नवृत्तमिव चलेदग्निमेव व्रतपदिग्निस्वेन भागते जैनोपथापदि स देवैनम् व्रतमानम् भजति व्रज्या भवत्यग्नदे रक्षो ने पुरोडाशमष्टाकपालम् निर्वपेद्यगुम् रक्षागुम् सचैरन्नग्निमेव रक्षोऽहमग्निस्वेन भागते जैनोपथापदि स देवास्माद् रक्षागस्य वहन्ति निशितालान्निर्वपे निशितालागुम् हिरण्यागुम् सिप्रेरते सम्प्रेरणान्येवैनानि हन्ति परिश्रिते जाजते वृक्षसामनम् भवचाराजक्षोऽग्नीयाज्यानवाक्ये भवतो रक्षसाविस्तृत्या अग्नदे रुद्रवदे पुरोडाशमष्टाकपालम् निर्वपे अभिचरम् नेषा वा अस्य घोरातनो यद्रुद्रस्तस्मादेवै नमावृष्टजिताजगात्रिमाच्छत्यग्नजे सुलभिमते पुरोडाशमष्टाकपालम् निर्वपे यस्य गावो वा पुरुषा वा प्रमीरे ऋणयो वा विभीजादेशा वा अस्य भेषज्यातनोर्यत्सुलभिमदेतदैवास्मै भेषजम् करोति सुलभिमते भोजे गन्धस्यापहद्या अग्नये क्षामपदे पुरोडाशमष्टाकपालम् निर्वपेत् सङ्ग्रामे संयत्ते भागथे देनैवैनकम् शमयित्वा परानभिनग्दिशति यमवरेषाम् विच्छन्ति देवति सजम् वरेषाम् प्रसमीनते जगदितकम् सङ्ग्राममभिवादेशदेतानुच्छ्रियेषाम् पूर्वापरा अन्वञ्च
प्रमेयम् दे पुरुषा हुदर्ह्यस्य त्रयतमार्गले क्षामवदे पुरोडा समष्टागपालम् दर्भवेद्भागचेले नैवै नगम् शमयति नैषाम् पुराजुषापदः प्रमेयतेऽभिवादे च रेतस्य गृहानक्षयस्य गृहान् दहत्यग्नदे क्षामपदे पुरोडा समष्टागपालम् दर्भवेद्भागचेले नैवै नगम् शमयति नास्यापरम् गृहान् दहति अग्नरे कामाजपुरोडासमष्टागपालम् निर्ववेद्यम् कामो नोपनमेदग्निमेव कामग्रस्मेन भागधेनोपधामदिशदेवेनम् कामेन समर्थयत्युपैनम् कामो नमत्यग्नरे जमिष्ठाजपुरोडासमष्टागपालम् निर्ववेत् संसमानः क्षेत्रे वासजातेषु वाग्निमेव जमिष्ठग्रस्वेन भागधेनोपधामदितेनैवेन्द्रियम् वीर्यम् धातृजस्य भ्रातृजेण जगदेर्जपुरोडाशमष्टागपालमेव जगच्छग्रस्वेन भागधेनोपधावत् स देवास्माद्रक्षागुंसिजपजति नैनमभिचरन् आयुष्मदे पुरोडाशमष्टागपालम् निर्वभेद्यः कामजेन सर्वमायुर्यामित्यग्निमेवायुष्मन्तग्रस्वेन भागधेनोपधावत् स स्मिन्नाजन्तथा सर्वमाजुरेत्यग्नजे जातवेदसे पुरोडासमष्टागपालम् निर्वभेद्भूतिकामोऽग्निमेव जातवेदसज्ञस्वेन भागधेनोऽवधावति स देवैनम् भूतिङ्गमयति भवत्येवाग्नजे रुक्मदे रोडासमष्टागपालम् निर्वभेद्दृक्कामोऽग्निमेव रुक्मम् तज्ञस्वेन भागधेनोऽवधावति स देवास्मिन् भुचन्दधादिरोचतदेवाग्नजे तेजस्वदे पुरोडासमष्टागपालम् निर्ववेत्तेजस्वामोऽग्निमेव तेजस्वम् तज्ज्ञस्वेन भागधेनोपधापदि स देवास्मिन् तेजो दधाति तेजस्वेव भवत्यग्नदे साहम् जाय पुरोडासमष्टागपालम् निर्ववेत् श्रीक्षमाणोऽग्निमेव साहम् तज्ज्ञस्वेन भागधेनोपधापदि सहदेजगुम् श्रीक्षते अग्नजेन्नपदे पुरोडाशमष्टागपालम् निर्ववेद्यः कामजेतान्नवान् श्रामित्यग्निमेवान्नवम् तज्ज्ञस्वेन भागधेनोपधावति स देवैनमन्नवन्तम् करोत्तन्नवानेव भवद्यग्नजेन्नादादपुरोडाशमष्टागपालम् निर्ववेद्यः कामजेतान्नादश्रामित्यग्निमेवान्नादज्ञस्वेन भागधेनोपधावति स देवैनमन्नादम् करोत्य नादेव भवत्यग्नजेन्न पददे पुरोडाशमष्टागपालम् निर्ववेद्यः कामलेदान्न पदिश्यामित्यग्निमेवान्न पदिज्ञस्वेन भागधेनोपधावति स देवैनमन्न पदिम् करोत्यन्न पदिरेव भवत्यग्नदेवमानाद पुरोडाशमष्टागपालम् निर्ववेदग्नदेवावकादाग्नदेशु सदेज्योगामया वेगदग्नदेवमानाय निर्वपदि प्राणमेवास्मिन् ग्नदेवावकादवासमेवास्मिन् तेन तथा जगदग्नदेशु जलहालुदेवास्मिन् तेन तथा त्रिदगदेतासम्भवदेवत्येवैकामेव निर्ववेच्चक्षुष्कामो यदग्नदेवमानाय निर्ववदे प्राणमेवास्मिन् तेन तथा जगदग्नदेवावकाजवासमेवास्मिन् तेन तथा जगदग्नदेशु जले चक्षुदेवास्मिन् तेन तथा त्रिदगव्यम्भो भवदुत्रैव पश्यत्यग्नदे पुत्रवदे पुरोडासमष्टागपालम् निर्ववेदिन्द्राय पुत्रणे पुरोडासमेकादशगपालम् प्रजागामोऽग्निरेवास्मै प्रजाम् प्रजनयतीन्द्रः प्रयच्छत्यग्नजे रसवदे च क्षीरे चलम् निर्ववेद्यः कामजे रसवाच्छामित्यग्निमेव रसवन्तग्रस्वेन भागधेनोपधावति स देवै नगुम् रसवन्तम् करो जलसवानेव भवत्य च क्षीरे भवत्याग्नेवादेशाय तजा साक्षादेव रसमवरुन्धेऽग्नदेव सुमदे पुरोडासमष्टागपालम् निर्ववेद्यः कामजे दासमान् स्यामित्यग्निमेव वसुमन्दर्गस्वेन भागधेनोपधावति स देवैनम् वसुमन्दम् करो दिवसमानेव भवद्यग्नदेवादिशते पुरोडासमष्टागपालम् निर्ववेत्सङ्ग्रामे सञ्ज
यद्देवाजं वा एष शशीर्षदयः सङ्ग्रामञ्जुगेषद्यग्निः खलु वै देवानाहां वाजसदग्निमेव वाजसदग्निस्वेन भागधेनोपधावति धावति वाजगृह्णन्ति वृत्रं जगति तगं सङ्ग्राममथो अग्निरिवनप्रतिकृष्टाकपाद्यस्याग्नावग्निमभ्यर्थले निर्दिष्टभागो वादेतजोरण्यो निर्दिष्टभागोऽन्यस्तौ सम्भवन्तौ गजमानमभिसम्भवदस्सरेश्वरात्मार्थोर्यदग्निजयेनैवदेनरुपपदभागधेनैवैनौ समरिनात्मार्च्छदिजमानोऽग्नयेज्योतिष्मदेवरोडासमष्टाकपालन्नर्वभेद्यस्याग्निरुद्धृतो हुतेऽग्निहोत्र उद्वादेतपलहादेत्यानोद्धृत्यरित्याहस्तत्तथा नकार्मेयद्भागथेदमधिपूर्वमुद्धृगतेयमपरोऽभ्युद्धृजेतेतान्येवावृक्षाणानि संविधानमन्थेति तत् प्रथमञ्जज्ञे अग्निस्वाद्यो नैरथिजातवेदाः सकारत्रिजा त्रिष्टुभाजगद्या देवेभ्यो हव्यं वहतु प्रजानन्यति छन्दोभिरेवेनज्ञस्वाद्यो नेत्रजनगद्वेषवावसोऽग्निरित्याहुर्ज्योतिस्वास्तपदापतितमि जगदग्नजे ज्योतिष्मदे नृपपरिगदेवास्य ज्योतिःपरापतितं तदेवापरुन्धे वैश्वानरं द्वादशकपालं नर्ववेद्वारुणं चरुन्दधिक्रामे चरमभिषस्यमानो यद्वैश्वानरो द्वादशकपालो भवति संवत्सरो वा अग्निर्वैश्वानरः संवत्सरेणैवैनज्ञस्पदयत्यपपापं वर्णगं हते वारुणेणैवैनं वरुणपाशान्मुञ्चति दधिक्रारुण्णा पुनादिहिरण्यं दक्षिणा पवित्रं वै हिरण्यं पुनाद्येवैनमाध्यमस्यान्नं भवत्य संवत्सरो वादेतस्याशान्तो योनिं भजादे पशूनां योनं भजादे सन्भुजान्न विन्दते यद्वैश्वानरो द्वादशकपालो भवति संवत्सरो वा अग्निर्वैश्वानरः संवत्सरमेव भागभेदेन शमयति सोऽस्मै शान्तस्माद्योने वारुणेनैवैनं वरुणपाशान्मुञ्चरितधिक्रावण्णा पुनादिहिरण्यं दक्षिणा पवित्रं वै हिरण्यं पुनाद्येवैनं विन्दते प्रजां वैश्वानरं द्वादशकपालं दर्वभेद्पुत्रे जातेलष्टाकपालो भवति गायत्र्यैवैनं ब्रह्मवर्चसेन पुनादिजन्नवकपालस्त्रिवदैवास्मिन् तेजो तथा दिगब्दशकपालो विराजैवास्मिन्नन्नाद्यं तथा दिगदेकादशकपालस्तुष्टुभैवास्मिन्निन्द्रिगं तथा दिगद्वादशकपालो जगत्यैवास्मिन् वशोन् तथा दिगस्मिन् जातजेतामिष्ट्यं नृपपदि भूतदेवदेजस्यन्नादरिन्द्रियावेमान् भवत्यपवादेश सुवर्गाल्लोकाच्छिद्यते लोदश पूर्णमास जाते सन्नमावास्यां वाम्नमासीं वादिपादयति सुवर्गाय हि लोकाय दर्शपोर्णमासाभिज्येते वैश्वानरं वादशकपालं निर्ववेदमाभास्यां वापौर्णमासीं वादिपाद्य संवत्सरो वा अग्निर्वैश्वानरः संवत्सरमेव संवत्सरमेवास्मा उपदधाति सुवर्गस्थ लोकस्थ समष्ट्या अथो देवता देवान् वारभ्य सुवर्गं लोकमे दिवेरः वा एष देवानाय्योऽग्निमुद्वासयते न वादेतस्य ब्राह्मणारितायवः पुरान्नमच्छन्नाग्नेयमष्टाकपालं नर्वपेद्वैश्वानरं द्वादशकपालमग्निमुद्वासयिष्य नगरष्टाकपालो भवत्यष्टाक्षरागालक्रेगालक्रो ग्निस्तस्मादिच्छङ्करोत्यथो यथाजनयते वसङ्करोति तादृगेव तद्वादशकपालो वैश्वानरो भवति द्वादशमासाः संवत्सरः खलु वा अग्नेर्योनिस्वामेवैनैर्योनिङ्गमयत्याद्यपस्यान्नं भवति वैश्वानरं द्वादशकपालं निर्मपेन्मारुदगं सप्तकपालं ग्रामकामाहवनीये वैश्व
संवत्सरेणैवास्मै स जाता विश्वामयनि मारुतो भवति मरुतो वै देवानां विशो देवविषेणैवास्मै मनुष्य विषमवरुन्धे सप्तकपालो भवति सप्तगणा वै मरुतो देवास्मै स जाता नवरुन्धे नोत्समान आसादगति विषमेवास्मा अनुवर्त्मानं करोति आदित्यं जलं नर्वपेत् संग्राममुपप्रजास्यं निजं वा अदितिरस्यामेव पूर्वे प्रजतिष्ठन् देवेष्वागरं वा दशकपालं नर्वपेदायतनं गत्वा संवत्सरो वा अग्निर्वेष्वानरः संवत्सरः खलु वै रेखाणामायतनमेतस्माद्वा आयतनाद्देव असुरान च जनयद्वैष्वानरं वा दशकपालं नर्वपद देवानामेवायतनयत दे जगति तरुं संग्रामस्मिन् वा एतौ प्रजातेजो विद्विषाणजोरं नमत्ति वैश्वानरं वा दशकपालं नर्वपेद्विद्विषाणजोरं नन्दग्ध्वा संवत्सरो वा अग्निर्वैश्वानरः संवत्सरस्वरितमेवात्तिनास्मिन् प्रजाते संवत्सरायवादेतौ सममातेजौ सममातेतजोरुजः पूर्वोऽभिदृह्यतिकं वरुणो गृह्णाति वैश्वानरं वा दशकपालं नर्वपे समवानयोः पूर्वभिद्रुह्य संवत्सरो वा अग्निर्वैश्वानरः संवत्सरमेवात्वा निर्वरुणं वरस्तादभिर्यनैनं वरुणो गृह्णात्याव्यं वा रेष प्रतिगृह्णादिजोऽभिं प्रतिगृह्णादि वैश्वानरं वा दशकपालं गर्ववेदभिं प्रतिगृह्य संवत्सरो वा अग्निर्वैश्वानरः संवत्सरस्वदिताय प्रतिगृह्णादिनाव्यं प्रतिगृह्णात्यात्मनो ेषमात्रामात्मदिलबुभजादत्प्रतिगृह्णात्यश्वं वा पुरुषं वा वैश्वानरं वा दशकपालं नर्ववेदुभजादत्प्रतिगृह्य संवत्सरो वा अग्निर्वैश्वानरः संवत्सरस्वदितमेवादिगृह्णादिनात्मनो मात्रामाप्नोति वैश्वानरं वा दशकपालं नर्ववेत्सनिवेश्यन् संवत्सरो वा अग्निर्वैश्वानरो यदा खलु वै संवत्सरं जनतायाचरत्यधनार्थो भवति यद्वैश्वानरं वा दशकपालं नर्ववति संवत्सरसादामेव सनिमभिप्रच्छवदे दानकामास्मै प्रजा भवन्ति यो वै संवत्सरं वयुजनविन्दत्यप्रदक्षानो वै स भवत्येतमेव वैश्वानरं पुनरागत्य नर्ववेद्यमेव प्रयुङ्क्ते तं भागभेदेन विमुञ्चति प्रतिष्ठत्येन राजस्वोत्तमाङ्गामाजयत्तां भ्रातृभुजाय प्रहृणुजान्यरजमेवास्मै प्रहृणोति ऐन्द्रं चरं नर्ववेत् पशुकाम ऐन्द्रा वै पशवलिन्द्रमेव स्वेन भागधेनोपधापति स दैवास्मै पशून् प्रयच्छति पशुमानेव भवति सरुद्भवति स्वा दैवास्मै यो मे पशून् प्रजनयतीन्द्राजेन्द्रियापते पुरोणासमेकादशकपालं नर्ववेत् पशुकामैन्द्रियं वै पशवलिन्द्रमेवेन्द्रियावन्तज्ञस्वेन भागधेनोपधापति स दैवा स्मानिन्द्रियं विशुन् प्रयच्छति पशुमानेव भवतीन्द्राय कर्मपदे समेकादशकपालं नर्ववेद् ब्रह्मवर्चसकामां ब्रह्मवर्चसं वै कर्मेन्द्रमेव कर्मवन्तज्ञस्वेन भागधेनोपधापति स दैवास्मिन् ब्रह्मवर्चसं दधाति ब्रह्मवर्चस्येव भवतीन्द्रायार्कपदे पुरोडासमेकादशकपालं नर्ववेदन्नकामोर्गो वै देवानाम न्नमिन्द्रमेवार्कवं तद्वस्वेन भागधेनोपधापति स देवास्मा अन्नं प्रयच्छत्यन्नादेव भवतीन्द्राय कर्मपदे पुरोडासमेकादशकपालं नर्ववेदिन्द्रायेन्द्रियापद इन्द्रायार्कपदे भूतिकामो कर्मपदे नर्ववदि शिरदेवास्य तेन करोति यदिन्द्रायेन्द्रियापद आत्मानमेवास्य तेन करोति यदिन्द्रायार्कपदे भूतदेवान्नाद्य प्रतिष्ठति भवत्येवेन्द्रायागं होमुचे पुरोडासमेकादशकपालं
विष्णुर्यज्ञो देवताभिश्चैवैनैर्यज्ञेन चाभिचरति सरस्वत्याज्य भागा भवति वाग्मै सरस्वती वाचैवैनमभिचरति बृहस्पत्यश्चरद्भवति ब्रह्म वै देवानां बृहस्पतिर्ब्रह्मणैवैनमभिचरति प्रति वै परस्तादभिचरन्तमभिचरन् द्वे द्वे पुरोनुवाक्ये खलु जातति प्रयज्ञा एतदेव जेनाभितर्यमाणो देवताभिरेव देवराः यज्ञेन यज्ञम् वाचा वाचम् ब्रह्मणा ब्रह्म स देवताः शैव यज्ञम् च मज्जतो व्यवसर्पदितस्य न कुतश्च नो वाजातो भवति नैनमभिचरन् स्तृणुराज्ञा वैष्णवमेकादशकपागन्धर्ववेद्य यज्ञानावनमेदग्निः सर्वा देवता विष्णुर्यज्ञोः चैव विष्णुम् तस्मेन भागधेनोपधावदितावेवास्मै यज्ञम् प्रयच्छत उपैनै यज्ञानमत्याज्ञा वैष्णवम् कृते चरम् निर्ववेचक्षुष्कामोऽग्नेर्वै चक्षुषा मनुष्या विपश्यन्ति यज्ञस्य देवा अग्निम् चैव विष्णुम् तस्मेन भागधेनोपधावदितावेवास्मिन् चक्षुर्भक्तश्चक्षुष्मानेव भवति हस्तम् दुरापि सुना देवास्मै चक्षुः प्रजनयते भवति तेजो वैकृतम् तेजश्चक्षुस्तेजसैवास्मै तेजश्चक्षरपरिन्धरिन्द्रियम् वै वेदम् रन्धभ्यादृजो यजमानो यजमानस्याद्फलकल्पामृति निर्वपेद्भ्यादृजे यजमानेनास्येन्द्रियम् वेद्यम् वृन्दे पुरा वाचः प्रवदिको निर्वपेद्यावत्येव वाग्वामप्रोदिताम् भ्यादृजस्य वृन्दे तामस्य वाचम् प्रवदन्ति मन्या वाचो नु प्रवदन्ति तायिन्द्रियम् वेर्यम् यजमाने दधत्याग्ना वैष्णवमष्टाकपालम् निर्ववेत्रादस्तवनस्याकाले सरस्वत्याज्यभागास्याद्बारहस्तश्चलुर्यदष्टाकपालो भवत्यष्टाक्षरागायत्रेगायत्रम् प्रादस्सवनम् प्रादस्सवनमेव नाप्नोत्याग्ना वैष्णवमेकादशकपालम् निर्ववेन्माध्यम् दिनस्य शवनस्याकाले सरस्वत्याज्यभागास्याद्बारहस्पत्यश्चलुर्यदेकादशकपालोकपत्येकादशाक्षरा दृष्टुप्रेष्टुभम् माध्यम् दिनकम् सवनम् माध्यम् दिनमेव सवनम् तेनाप्नोत्याग्ना वैष्णवम् द्वादशकपालम् निर्ववेद्यतेजसवनस्याकाले सरस्वत्याज्यभागास्याद्बारहस्पत्यश्चलुर्यद्वादशकपालो भवति द्वादशाक्षरा जगति जागतम् तृतेजसवनम् तृतेजसवनमेव तेनाप्नोति देवताभिरेव देवता प्रतिचरति यज्ञेन यज्ञम् वाचा वाचम् ब्रह्मणा ब्रह्मकपालैरेव छन्दायस्याप्नोति पुरोणाशैः सवनानि नेत्रावरुणमेककपालम् निर्ववेद्वशादे काले नैवासौ भ्रातृजस्य वशानो बन्ध्यासो एवैषैकस्यैककपालो भवति न हि कपालैः पशुमर्हत्याप्तुम् असावादित्यो नव्यरोच तदस्मै देवाः प्रायश्चित्यमैच्छन्तस्मादेतगुम् सोमारौद्रम् चरम् निरपपन्ते नैवास्मिन् रुचमदसर्यो ब्रह्मवर्चसकामस्यात्तस्मादेतगुम् सोमारौद्रम् चरम् निर्मवे सोमम् चैव रुद्रम् च स्वेन भागधेनोपधावदितावेवास्मिन् ब्रह्मवर्चसम् धत्तो ब्रह्मवर्चस्येव भवलिश्यापूर्णमासेन रुद्रो वै दृश्य सोमः पूर्णमासः साक्षादेव ब्रह्मवर्चसमवरुन्धे परिश्रुते लालयते ब्रह्मवर्चसस्य परिगृहेत्यै श्वेतायैः श्वेतवत्सादे दुग्धम् असितमार्ज्यम् भवत्याज्यम् प्रोक्षणमार्जेन मार्जयन्ते यावदेव ब्रह्मवर्च
सर्वं करोत्यति ब्रह्मवत्त संग्रजत जिद्याहुरेश्वरो दुश्चर्मा भवितो रिति मानवीर चौधाये गुर्यात् यद्वैकं च मनुरपदत्तद्भेषजं भेषजमेवास्मै करोति यदि विभेदात् दुश्चर्मा भविष्यामेति सोमा पौष्णं चरं गर्वपेत् सौम्यो वै देवतजा पुरुषः पौष्णा पशपस्वदैवास्मै देवतजा पशुभिस्त्वचं करोति दुष्कर्म भवति सोमा रौद्रं शरण्यर्वपेत् प्रजा कामः सोमो वैरदोधा अग्निः प्रजानाः मृतनजिता सोमदेवास्मैरे दोदधाग्निः प्रजा मृगनयदिविन्दरे प्रजा सोमा रौद्रं शरण्यर्वपेदभिचरम् सौन्द्रो वै देवतजा स्वायाय वैनं देवतानि निष्क्रिय रुद्रायापि दधाति भाजगार्तिमार्च्छति सोमा रौद्रं चरङ्गर्वपेद्योगामया वै सोमं वालेतस्सरसो गच्छत्यग्निगं सदेवस्य ज्योगामयति सोमा देवासरसं निष्क्रेणाद्यग्ने शरीरमुदयदेता सम्भवति जीवत्येव सोमा रुद्रयोर्वादेतं ग्रसितगं होता निश्चिलति शरीरेश्वर ृणोति सोमा रौद्रं चरण्यः कामदस्मेऽस्मा आगतमे भ्रातृन्दन जयमिति वेदं वलिगिह्यार्थमध्यन्यादध्यन्नार्थं वलिहितस्त्रणीयादध्यन्नार्थमिध्वस्याध्यादध्यन्नस्वदेवास्मा आगतमे भ्रातृजन ऐन्द्रमेकादशकपालं नर्वपेन्मारुतगुं सप्तकपालं ग्रामकामजिन्द्रं चैव मरुतश्च स्वेन भागभेदेनोऽवधावद तदेवास्मै सदा तान् प्रगच्छन्ति ग्राम्येव भवत्याह मनीय ऐन्द्रमधिश्रगतिगालिकवत्ये मारुतं पापवस्तदस्रविधृत्ते सप्तकपालो मारुतो भवति सप्तगणामे मरुतो गणश देवास्मै सदा तानवरुन्धे नोच्यमान आसादयति विषमेवास्मा अनुपत्मानं करोत्येतामेव नर्वपेद्यः कामदे तक्षत्राय च विशेष समदं दध्यामित्यैन्द्रस्यावद्यं ब्रोजादिन्द्राजानो ब्रोहेत्त्वाश्राव्य ब्रोजान् मरुतो यजेति मारुतस्यावद्यं ब्रोजान् मरुद्यो नो ब्रोहेत्त्वाश्राव्य ब्रोजादिन्द्रैं यजेति स्वदेवैभ्यो भागधेजे समदं दधाति ष्ठन्द्वेतामेव नर्वपेद्यः कामदेतकल्पेरन्निति यथा देवतमपदाय यथा देवतैङ्गजयद्भागखेदेनैवैनानि यथा यथङ्गत्वयति कल्पं तदेवैन्द्रमेकादशकपालं नर्वपेद्वैश्वदेवं द्वादशकपालं ग्रामकामगिन्द्रं चैव विश्वागिश्च देवान् स्वेन भागखेदेनोपधावद तदेवास्मै स जातान् प्रगच्छन्ति ग्राम्येव ैन्द्रस्यापदायैन्द्रस्योपरिष्टानिन्द्रजेणैवास्मा उभरतः स जातान् परिगृह्णात्युपाधार्य पूर्वजं वासो दक्षिणा स जातानामुपहित्ये विष्णये दुग्धे पर्यङ्गमं शरं नर्वपेन्मरुद्भ्यो ग्रामकामः कृष्णयै वै पयसो मरुतो जाताः कृष्णयै पर्यङ्गवामानुताः खलु वै देवतजा स जाता मरुतदेव नोपधावदितदेवास्मे स जातान् प्रगच्छन्ति ग्राम्येव भवति प्रियपदीयाज्यानुभाग्ये भवतः प्रियमेवै नगुं समानानाहङ्करो निद्विपदा पुरोनुभाग्या भवति द्विपददेवा वरुन्धे चतुष्पदा याज्या चतुष्पददेव पशो न वरुन्धे देवासुराः संयत्ता आसं ते देवामिषो विक्रिया आसं ते ्रामन्नग्निर्वसुभिः सोमो रुद्रेन्द्र मरुद्धर्वर्ण आदित्ये स्वयन्द्रः प्रजापतिमुपाधावत्तमेतया ज्ञान्याजनग्नजे वसुमदे पुरोडाशमष्टागपालं निरमपत् सोमाय रुद्रपदे चरुमिन्द्राय मरुत्पदे पुरोडाशमेकादशगपालं वरुणायादि
आदित्यपदे जलम् ततो वाणिन्द्रम् देवा ज्येष्ठ्याजाभिसमजानतयस्रमाणेर्मिथो विप्रजस्यात्मवेदयासम् ज्ञान्यायाजदेवसुमदेवरोडाशमष्टागपालम् निर्मपेत् सोमाय रुद्रपते चलमिन्द्राज मयुत्पदे पुरोडाशमेकादशकपालम् वरुणाजादित्यपदे चलमिन्द्रमेवेनम् भोदम् ज्येष्ठ्याज समानाभिसञ्जानदेवसिष्ठः समानानाम् भवति हिरण्यगर्भावोहगत्प्रजापदे सवेदपुत्रः पितरगम् समातरगम् ससोदर्भुवत्सभुवत्पुनर्मघः सद्यामोर्णोदन्तरिक्षगम् ससुवस्स विश्वाभुवो अभवत्स आभवत् उदुर्जम् चित्रम् सप्रत्नवर्णवेजसाग्नेः द्युम्नेन संयता बृहत्ततम् सभानुनाः ज्ञाव्यावेधसस्वतस्कलिहस्ते दधानो नर्याभूणि अग्निर्भवण्डजिपतेन देवागम् सप्ताचक्राणो अमृतानि विश्वाः हिरण्यपाणिमोदरेश विकारमुपःपरे सचेत्ता देवतापदम् वाममद्य सपितर्वाममुश्रो दिवे दिवे वाममस्मभ्यगुम् सावीः वामस्व हि क्षयस्य देवभूरे रजाधिजा वामभाजस्याम बलित्था पर्वदानाम् छिद्रम् विभर्षि पृथिवि भूमि प्रवत्वदि मन्धाधिनोषि महिनि स्तोमासस्वामिचारिणि प्रदिष्टो भन्दक्तुभिः प्रजावाजन्नहेषन्दम् पेरुमस्य सर्जुनि मृदोदरेण सख्या स चेदजो मानरिषे धर्यस्वमीतः अयञ्य सोमोऽन्यथा यस्मै तस्मानिन्द्रम् प्रतिरमेऽन्यच्छ आपाहान्तमन्यस्त्रमलप्रभर्माधुनिश्रिमे वाच्छलमागमृजेषे स्वमो विश्वाहान्यरसावनानिनार्वागिन्द्रम् प्रतिमानानि देभो प्रसुवानः स्वमरुदयिष्टिकेतेन्द्राय ब्रह्मरमदग्निरच्छन्ने क्षरायम् दासि सवसस्तुरस्यान्वर्यच्छगृणते भद्रम् नृगुम्भ समाधस्ते मदम् चतुष्मयम् च ब्रह्मणरो ब्रह्मकृतः समर्यन् अर्को वायत्तुलते सोमचक्षास्तत्रेदिन्द्रो दशते वृत्सुतुर्या वषक्ते विष्णवास आकृणोमि तन्मे दुषस्वशिविष्टहव्यम् वर्धम् दुत्वा सुष्ठुतयो गिरो मे यूयम् पादस्वस्तिभिः सदा नः प्रदत्ते अद्य शिविष्टनामार्यशकंसामि वयुनानि विद्वान् तन्त्वा गृणामि तपसमदवीराम् क्षजम् तमस्य रजसः पराके किमित्ते विष्णोपरिचक्ष्यम् भूत्वयद्वपक्षे शिविष्टो अस्मि मावर्पो अस्मदपगोहले तद्यधन्यरूपः समिथे बभूत अग्ने दादाशुषे रजम् वीरवन्तम् परेण सम् शिशेषिणः सोऽनुमदः दानो अग्ने शचिनो दासहस्रिणो दुरोणवाजग्निश्रुत्या अपावृथि प्राचेद्या वा पृथिवी ब्रह्मणागृहि सुवर्णशुक्रमृषसो विदिद्युतुः अग्न्यर्गाद्रविणम् वीरपेशा अग्निर्षय्यः सहस्रासनोति अग्न्यर्दिवि हव्यमाददानान्यर्धमानि विभृता पुरुत्रा मानामर्थेरातोभर हिरण्यबोधम् तनोदरेवाश्वहिरण्यम् तत्ते रुक्मो न रोचतस्वधावः उभे सुश्चन्द्रसर्पिषो दर्वे श्रेणेष आसनि उतो न उत्पुकोर्या बुच्छेषु शमसस्पदनिषव्यस्तो दृभ्य आभर वायोशतगम् हरेण युवस्वपोष्याणाम् उतपादे सहस्रिणोरथ आजादुपाजसा त्वयाभिर्यासिताश्वागम् समर्च्छा नियुद्धर्वाजभिष्टदे द्रोणे दिनो रजगम् सुभोदसंयुवेह निवेदमद्यमश्वियम् च राधः देवदेर्न सधमादगिन्द्रे सन्तु विवाजाः क्षुमन्दोजाभिर्मदेवा हेमागम् यद्वेवतस्तोदास्यात्वापतो मघो नः प्रेदुहरिवश्रुतस्य ओ